ॐ श्रीमन्मङ्गलमूर्तये गणाधिपतये स्वाहा। ॐ लक्ष्मीनारायणाभ्यां स्वाहा। ॐ उमामहेश्वराभ्यां स्वाहा। ॐ वाणी हिरण्यगर्भाभ्यां स्वाहा। ॐ श्रीपुरन्दराभ्यां स्वाहा। ॐ मातपितृचरणकमलेभ्यो स्वाहा। ॐ इष्टदेवताभ्यो स्वाहा। ॐ कुलदेवताभ्यो स्वाहा। ॐ ग्रामदेवताभ्यो स्वाहा। ॐ स्थानदेवताभ्यो स्वाहा। ॐ वास्तुदेवताभ्यो स्वाहा। ॐ सर्वेभ्यो देवेभ्यो स्वाहा। ॐ सर्वेभ्यो ब्राह्मणेभ्यो स्वाहा। सिद्धिबुद्धिसहिताय श्रीमन्मङ्गलमूर्तये गणाधिपतये स्वाहा। ॐ कलशाधिष्ठितदेवताभ्यो स्वाहा। ॐ पञ्चलोकपालदेवताभ्यो स्वाहा। ॐ दशदिक्पालदेवताभ्यो स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीमामृतात् स्वाहा। अग्निपये स्मोहनं मा यथा बाणप्रहाराणां कवचं वारिकं भवेत् तद्वत्रैवोपघातानां शान्तिर्भवति वारिणः। यज्ञनारायण।